ఆదిత్యహృదయము ధ్యానం. ధ్యేయ సదా సవితృమండల మధ్యవర్తి నారాయణ సరసిజాసన సన్నివిష్ణః కేయూరవాన్ మకరకుండలవాన్ కిరీటీ హరి హిరణ్మయ వపుద్రుత శంఖచక్రః. స్తోత్రం. తతో యుద్ధ పరిశ్రాంతం సమరే చింతయాస్మితం రావణం జాగ్రతో దృశ్య యుద్ధాయ సముపస్థితం దైవత్తైః చ సమాగమ్య దృష్టమభ్యాగతో రణం ఉపాగమ్య బ్రవీద్రామ మగస్త్యో భగవన్ ఋషిః రామ రామ మహాబాహో శృణుగుహ్యం సనాతనం येन सर्वा नरीन् वत्स समरे विजयस्यपि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं मायुर्वर्धनमुत्तमं रश्मिनं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्तन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिभिगस्तभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्यां यस्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः सुवर्णसदृशो भानुः सर्वरेतादिवाकरः हरिद्वंसः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनशम्भुस्पष्टां मार्ताण्डां सुमान् हिरण्यगर्भः शिशिरः स्तवनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो वेदी ऋग्यजुस्सामसागरः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः अतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणा मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय
ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिविघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदस्य क्रतवत्सैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एवमापस्सु कृच्छेषु कान्तान्तेषु भयेषु च कीर्तयन् पुरुषः कच्చి नावसीदति राघव पूजयस्त्वैनमेकाग्रो देवदेवं जगत्स्थितम् एतत् त्रिगुणितं जत्वां युद्धेषु विजयप्यसि अस्मिन् क्षणे महाबाहो रावणं त्वः पदिप्यसि एवमुक्त्वां तदागस्त्यो जगाम च यदागतम् एतत् श्रुत्वा महातेजा नष्टकोशोऽभवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यप्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्यः शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वमत्येन महातावदे तस्य द्रुतोऽभवत् अधरविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वां सुरगणमध्यगतो वच सर्वेतिः।